ओम श्री गुरुभ्यो नमः। हरि ओम। ओम प्रातरग्निं प्रातरिन्द्रं हवामहे प्रातर्मित्रावरुणाः प्रातरश्विनाः प्रातर्भगं पूषणं ब्रह्माणस्पतिं प्रातः सोमामुतरुद्रं हवामहे प्रातरजितं भगामुग्रं हवामहे वयं पुत्रमदितेर्यो विधर्ता आर्द्रस्तिध्यं मन्यमानस्तुरस्तिद्राजा आचिध्यं भगं भक्षीत्याह भगः प्रणेतर्भगसत्याराधो भगे मां धियमुदवाददन्नः भगः प्रणो जनयगोभिरस्वैर्भगः प्रनृवन्नृवन्तस्याम उतेदानीं भगवन्तस्यामोतः प्रापित्वा उत मध्ये अह्नाम् उतोदितो मघवन् सूर्यस्य वयं देवानां सुमतो स्याम भगा एव भगावाम् अस्तु देवस्तेना वयं भगवन्तस्याम तन्त्वा भग सर्वैज्यो हवीमिशनो भगपुर एता भावेह समध्वरायोसुसो नमन्ततिक्रावे वसुचाये पदाय अर्वाचीनं वासुविदं भगम् मे रथामिवास्वा आवाजिन आवाहन्तो अस्वा आवतीर्गो मातीर्ण उषासो वीरवाती समायच्छन्तु भद्राः कृतं दुहाना विश्वतः प्रपीता यूयं पात स्वस्तिभिः सदा आनः। ओम उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। श्रीमण्डपस्थदेवताभ्यो नमः। ओम सर्वमण्डप